सुप्रभातं छात्राः। कथं सन्ति सर्वे? मन्येऽहं सर्वे सम्यक् रूपेण भवन्ति। अहम् अद्य भवतां कृते किञ्चित् काश्चन उपदेश मूलक नीतिमूलकः वाक्यानि वदामि, सर्वे ध्यानेन शृण्वन्तु। मनुष्यः तस्य कार्येण उत्तरोत्तर उन्नतिं प्राप्नोति, उत्तमकार्येण विख्यातो भूत्वा यशः लभते। तस्मै जीवनस्य मानदण्डः कर्म एव मन्यते। अतः प्रत्येकं कार्यं चिन्तयित्वा कुर्यात्, अपि च कार्यस्य समाप्तिम् अनन्तरं समीक्षा कुर्यात्। कार्य कथं भवेत् तथा तस्य कर्मस्य दिशा सम्बन्धितान् काश्चन श्लोकान् वदामि, एवं च तेषाम् अर्थम् अपि वदामि। सर्वे कृष्णेन भूत्वा शृण्वन्तु। प्रथमं श्लोकं भवति, तस्मात् सक्तः सततं कार्यं कर्म समाचर, असक्तो यचरन् कर्मं परमाप्नोति पुरुष। एतस्य अर्थः भवति, फलस्य आशा न कृत्वा अनासक्त भावेन कर्तव्यं करणीयम्। आचार्येण अनासक्तः भूत्वा यदि कार्यं करिष्यति तर्हि परमं पदं लब्ध्वा मुक्तिं प्राप्स्यति। द्वितीयं भवति, दहत्याग्निः वाक्यक्तु तृष्णीं भाति दिवाकर, तृष्णीं धार्यते लोकान् वसुधा सदा सचराचरम्। एतस्य अर्थः भवति, विना शब्द अग्निः दहति, सूर्यः निशब्देन किरणं वितरति, पृथ्वी तृष्णीमेव जनान् धारणं करोति। अतः स्वल्पवचनम् उक्त्वा अधिकं कार्यं करणीयम्। तृतीयं भवति, चलच्चित्तं चलद्वित्तं चलज्जीवन यौवनं चलाचलमिदं सर्वं कीर्तियस्य स जीवति। एतस्य अर्थः भवति, मनुष्य धनं जीवनं यौवनं च एते सर्व आयाति जायाति च, परं सत्कर्मण्य अर्जित कीर्तिः अमरं करोति। अतः सर्वे इदानीं यत् करणीयं तदेव करणीयं। विगतवार्ताम् अनुशोचनं मा कुरु। तद् गता अस्ति यत् तदेव विगता एव चिन्तनीयम्। अस्तु, सर्वेषां